घ्या ते पल्लवी ताई. हा, म्हणू का? हां. ओम विष्णू विष्णू वषट्कार भूत भव्य भवत्प्रभु भूतकृद्भूतकृद्भाव भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्येता प्रधान पुरुषेश्वरः नारसिंह श्रीमान् केशव पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शंभुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभोमर प्रभुः विश्वकर्मा मनुस्पष्टा स्थविष्टस्थविरो ध्रुवः अग्राह्य शाश्वत कृष्णो लोहिताक्ष प्रतर्दनः प्रभुतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञ कृतिरात्मवान् सुरेश शरणं शर्म विश्वरेता प्रजाभवः अह संवत्सरो व्यालः प्रत्यय सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः कुशाकपिरमेयात्मा सर्वयोग विनिस्वतः वसुर्वसुमना सत्य समात्मा संहितः समः अमोघ पुंडरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु चिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्टं चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विषयो निपुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघ शुचिरोर्जितः अतीन्द्रसङ्ग्रह सर्गो धूतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपु श्रीमान मे आत्मा महाकृतु महेश्वासो महीभर्ता श्रीनिवास सतां गतिः अनिरुद्धस्तुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनोहंस सुपर्णो भुजगोत्तमः हिरण्यनाभसुतपः पद्मनाभ प्रजापतिः अमृत्युसवतृक्सिंह सन्धाता सन्निवास्तिरः अजो दुर्मशनशास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निमिषोऽनिमिषस्त्रग्वी वाचस्पतिरुदारधिः अग्रणिर्कामणिर्सेमा न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः महत्संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्छुचिः सिद्धार्थ सिद्ध संकल्प सिद्धि साधना प्रसाही ऋषभ विष्णु ऋषपर्वा विष्णुधरः वर्धनो वर्धमानश्च वियुक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो भुवनरूप शिपि विष्टप्रकाशनः ओजस्तेजोतिधर प्रकाशात्मा प्रतापनः क्रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रशुभास्कर द्वितिः अमृताशुद्धो भानु शशबिन्दुसुरेश्वरः औषधं जगतस्येतु सत्यधर्मपराक्रमः भूतभव्य भवन्नाथ पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रदुः प्रभुः युगादि कृत्युगावर्तो नैकमायो महाशनः अदृशो व्यक्तरूपश्च सहस्रजितनन्दजित् इष्टो विशिष्टशिष्टेष्ट शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राणदो वासवानुजः अपानिधिष्ठानम् अप्रमत्तं प्रतिष्ठितः स्कन्दस्कन्दोदरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवो पुरन्दरः अशोकस्तारणस्तारः शूरः शौर्यचणेश्वरः अनुकूलशतावर्त पद्मी पद्मनिपेक्षणः पद्मनाभो रविन्दाक्ष पद्मगर्भ शरीरकृत् महर्षि रुद्धात्मा महाक्षो गरुडध्वजः
अतुल शरभो भीम समयज्ञ हविर्हरिः सर्वलक्षण लक्षणो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरस्तः महीधरो महाभागो वेगवानमिताशनः उद्भवश्रोभणो देवस्ते गर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परधि परमस्पष्ट तुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरधोक्षजः क्रतुस्तुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणु प्रमाणं बीजमव्यम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्टो गुरुधर्मयोपो महामखः नक्षत्रनेमिर्नक्षत्रे क्षमश्यामुत्समीहनः यज्ञैजो महेजश्च क्रतुस्तत्त्वं सतां गतिः सर्वदर्शी मुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरतः सुमुखः सुक्ष्म सुघोष सुखदस्तु मनोहरोजितक्रोधो वीरबाहुर्विदारणः स्वापुनः व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सतसक्षरमक्षरम् अविज्ञाता सहस्राक्षं विधाता कृतलक्षणः गभस्ति नेमि सत्त्वस्थं सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभूद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपस्सोमपुरुजित्पुरुषोत्तमः विनयो जय सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महारसाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभिरोगान् गुप्तश्चक्रगदाधरः वेदास्माङ्गुचितः कृष्णो तुलः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षो पुष्कराक्षो महामनाः भगवान् भगानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशु दारुणो द्रविणप्रदः दिवि स्पृक्सर्वदृग्व्यासो वाचस्पतिर्यो निजः सामगस्साम निर्वाणं भेषजं विशक् सन्न्यासकृच्छमशान्तो निष्ठा शान्तिपरायणम् शुभाङ्ग शान्तिदस्रष्टा कुमुदक्वलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ताक्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमतां वरः श्रीधर श्रीनिवास श्रीनिधि श्रीभावनः श्रीधर श्रीकर श्रेय श्रीमल्लोकात्रयाश्रयः स्वक्षस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्ण सर्वतश्चक्षुरनिश शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः अर्चिस्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्ध प्रतिरथ प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरशौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशवः केशिः हरिः कामदेव कामपालः कामेकान्तकृतागमः अनिर्देशः पुर्विष्णु वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाकमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तवप्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवस्थिरतकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवासस्तु यामुनः भूता वासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः
एकोनैकस्य भक्तक्तिं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वाङ्गश्चन्दनाङ्गदी वीरः विषमशृण्ण कृताशीरश्चलश्चलः नमानिमानदो मन्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधचोधन्य सत्यमेधाधराधरा तेजो वृषोधुतिधर सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गस्तुतन्तु स्तन्तु वर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दर रत्ननाभस्तु लोचनः अर्को वाजसनशृङ्गे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनो निलः अमृताशोऽमृतवपुः सर्वज्ञ सर्वतोमुखः सुलभः सुरतसिद्ध शत्रुचिच्छत्रुतापनः न क्रोधोदुम्बरश्वस्त चाणुरान्ध्रनिषूदनः सहस्रार्जि सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृद्भयनाशनः अणुर्बृहत् कृशस्थूलो गुणभृन्निर्गुणो महान् अधृतस्वधृतस्वास्थ्य प्रग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगी शस्त्रकामदः आश्रमश्रमणक्षामः सुपर्णो वायुवाहनः धनुर्धनो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्य सप्तधर्मपरायणः अभिप्राय प्रिय कृत्प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुतभुग् विभुः रविर्विरोचन सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्ण सदा महर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिरप्ययः स्वस्तिद स्वस्तिकृत् स्वस्ति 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 दक्षिणः रौद्रकुण्डली चक्रे विक्रमयोजितशासनः शब्दातिकशब्दसः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणक्षमिणां वरः विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्य दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्यु अन्युर्भयापहः चतुरस्रो च गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पः सप्रजागरः ऊर्ध्वगः सत्पथाचार प्राणद प्रणवपणः प्रमाणं प्राणनिलय प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यं मन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दन सृष्टा क्षितिशप्पापनाशनः शङ्खपुन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः शङ्खपुन्नन्दकी चक्री शारङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओम नम इति पुढचं म्हणायचं का? हो घ्या ते फलश्रुती घ्या. इतिदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यनामशेषेण प्रकीर्तितं य इदं शृणुया नित्यं यश्चापि प्रकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्तेह च मानवः वेदान्तको ब्राह्मणस्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धस्य शाश्वत सुखमवाप्नुयात् धर्मार्थि प्राप्नुयात् धर्मार्थार्थी चार्थमाप्नुयात् कामान् वाप्नुयात् कामी प्रजार्थे प्राप्नुयात् प्रजाम् भक्तिमान्य सदोत्थाय सुचिद सद्गत मानसः सहस्रवासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वचिदाप्नोति वीर्यतेजश्च विन्दति भवत्यरोगो द्युतिमान् बलरूपगुणान्वितः
रोगार्थमुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्यते भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यभक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम शुभं विद्यते क्वचित् जन्ममृत्युजरा व्याधिं भयं नयोपजायते इमं सममदीयान श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्ति श्रीधुति स्मृति कीर्तिभिः न क्रोधो न समाश्चर्य न लोभो नाशुभा मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यो द्यो सच्चन्द्रार्क नक्षत्राखं दिशो भूमहोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः सुरगन्धर्व यक्षोरग्राक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं चित्प्रज्ञ एव च सर्वगमनामाचार प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः वशः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्म च वेदशास्त्राणि विज्ञानम् एतत् सर्वजनार्दनात् एको विष्णु महद्भूतं पृथक् पृथक् भूतान्यनेकशः त्रिलोकान्वाप्य भूतात्मा भुङ्क्ते विश्वभुग् भुग्वय्यः इमं समं भगवतो विष्णुर्व्यासेन कीर्तितं पठेदैच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगत् प्रभवाप्ययम् भजन्ति ये पुष्कराक्षं न ते याति पराभ ॐ तत्सदिति श्रीमहाभारते शतसहस्राय संहिताया वैयासिक्यानुशासनिके पर्वणि भीमयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनामस्तोत्रम् हरि ओम तत्सत् हरि ओम तत्सत् हरि ओम तत्सत् जय श्री कृष्ण योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्म संस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं कृष्णं वन्दे जगद्गुरुं